समः मध्यमः किं सिद्ध्यमस्य कर्तव्यं यन्मयाद्य करिष्यते अनुपश्य यथा पूर्वे प्रतिपश्य तथा परे सस्यमर्त्यः पच्यते सस्यमिवाजायते पुनः वैश्वानरः प्रविशते अतिथिर्ब्राह्मणो गृहान् तस्यैतां शान्तिं कुर्वन्ति हरवैवस्वतोदकम् आशा प्रतीक्षे सङ्गतं सुनृताम् चेष्टापूर्ते पुत्रपशूंश्च सर्वान् एतद्वृङ्क्ते पुरुषस्याल्पमेधसः यस्यानश्नन् वसति ब्राह्मणो गृहे तिस्रो रात्रि यदवात्सिर्गृहे मे अनश्नन् ब्रह्मन्नतिथिर्नमस्यः नमस्तेऽस्तु ब्रह्मन् स्वस्ति मेऽस्तु तस्मात् प्रतित्रीन् वर्णान् वृणीष्व शान्तसङ्कल्पः सुमना यथा स्यात् वीतमन्युर्गौतमो माभिमृत्यो त्वत्र सृष्टं माभिवदेत् प्रतीतः एतत्त्रयाणां प्रथमं वरं वृणे यथा पुरस्ताद्भविता प्रतीतः औद्दालकिरारुणिर्मत्प्रसृष्टः I am not hearing anything. I am not at all hearing anything. You are not able to hear. We can hear. We can hear. Gopalji, stop sharing your screen. You will be able to hear. न तत्र त्वं न जरया बिभेति उभे तीर्त्वा शनाया पिपासे शोकातिगो मोदते स्वर्गलोके सत्त्वमग्निं स्वर्गमध्येषि मृत्यो प्रब्रूहि त्वं श्रद्दधानाय मह्यम् स्वर्गलोका अमृतत्वं भजन्ते एतद्वितीयेन वृणे वरेण प्रते ब्रवीमि तदुमे निबोध स्वर्गमग्निं नचिकेतः प्रजानन् अनन्तलोकाप्यमथो प्रतिष्ठां विद्धि त्वमेतं निहितं गुहायां लोकादिमग्निं तमुवाच तस्मै या इष्टकायावतीर्वा यथा वा स चापि तत्प्रत्यवदद्यथोक्तम् अथास्य मृत्युः पुनरेवाहतुष्टः तमब्रवीत् प्रीयमाणो महात्मा वरं तवेहाद्य ददामि भूयः तवैव नाम्ना भवितायमग्निः शृङ्कां चेमामनेकरूपां गृहाण त्रिणाचिकेतस्त्रिभिरेत्यसन्धिं त्रिकर्मकृत् तरति जन्म मृत्युः ब्रह्मयज्ञं देवमीड्यं विदित्वा निचाये मां शान्तिमत्यन्तमेति त्रिणाचिकेतस्त्रयमेतद्विदित्वा एवं विद्वांश्चिनुते नाचिकेतं स मृत्युपाशान् पुरतः प्रणोद्य शोकातिगो मोदते स्वर्गलोके एष तेऽग्निर्नचिकेतः स्वर्गः यमवृणीथा द्वितीयेन वरेण एतमग्निं तवैव प्रवक्ष्यन्ति जनासः तृतीयं वरं नचिकेतो वृणीष्व येयं प्रेते विचिकित्सा मनुष्ये अस्तीत्येके नायमस्तीति चैके एतद्विद्यामनुशिष्टस्त्वयाहं वराणामेष वरस्तृतीयः देवैरत्रापि विचिकित्सितं पुरा नहि सुविज्ञेयमणुरेष धर्मः अन्यं वरं नचिकेतो वृणीष्व मामोपरोत्सीरति मा सृजैनम् देवैरत्रापि विचिकित्सितं किल त्वं च मृत्यो यन्न सुज्ञेयमात्थ वक्ता चास्य त्वादृगन्यो न लभ्यः नान्यो वरस्तुल्य एतस्य कश्चित् शतायुषः पुत्रपौत्रान् वृणीष्व बहून् पशून् हस्तिहिरण्यमश्वान् भूमेर्महदायतनं वृणीष्व स्वयं च जीव शरदो यावदिच्छसि एतत्तुल्यं यदि मन्यसे वरं वृणीष्व वित्तं चिरजीविकाञ्च महाभूमौ नचिकेतस्त्वमेधि कामानां त्वा कामभाजं करोमि
ये ये कामा दुर्लभमर्त्यलोके सर्वान् कामांश्छन्दतः प्रार्थयस्व इमा रामाः सरथास्ततूर्याः न हीदृशा लम्बनीया मनुष्यैः आविर्मत्प्रत्ताभिः परिचारयस्व नचिकेतो मरणं मानुप्राक्षीः स्वभावा मर्त्यश्चेदन्तकैतत् सर्वेन्द्रियाणां जरयन्ति तेजः अपि सर्वं जीवितमल्पमेव तवैव वाहास्तव नृत्यगीते न वित्तेन तर्पणीयो मनुष्यः लप्स्यामहे वित्तमद्राक्ष्मचेत्त्वा जीविष्यवदिशिष्यसि त्वं वरस्तु मे वरणीयः स एव अजीर्यतामवृतानामुपेत्य जीर्यन्मर्त्यः क्वदस्तः प्रजानन् अविद्यायन् वर्णरतिप्रमोदान् अतिदीर्घे जीविते को रमेत यस्मिन्निदं विचिकित्सन्ति मृत्यो यत्साम्पराये महति ब्रूहिणस्तत् योऽयं वरो गूढमनुप्रविष्टः नान्यं तस्मान्नचिकेता वृणीते। द्वितीया वल्ली अन्यच्छ्रेयोऽन्यदुतैव प्रेयः ते उभे नानार्थे पुरुषं सिनीतः तयोः श्रेय आददानस्य साधु भवति हीयतेऽर्थान्यौ प्रेयो वृणीते श्रेयश्च प्रेयश्च मनुष्यमेतः तौ सम्परीत्य विविनक्ति धीरः श्रेयो हि धीरोऽभिप्रेयसो वृणीते प्रेयो मन्दो योगक्षेमाद् वृणीते सत्त्वं प्रियान् प्रियरूपांश्च कामान् अभिध्यायन् नचिकेतोऽत्यस्राक्षीः नैतां शृङ्कां वित्तमयीमवाप्तः यस्यां मज्जन्ति बहवो मनुष्याः दूरमेते विपरीते विशूचे अविद्याया च विद्येति ज्ञाता विद्याभीप्सितं नचिकेतसं मन्ये नत्वा कामा बहवो लोलुपन्त अविद्यायामन्तरे वर्तमानाः स्वयं धीराः। Achaji, I have to take up the work call, so I'll let it play and I'll come after a few minutes. Okay? पंडितं मन्यमानाः दन्द्रम्यमाणाः पर्यन्ति मूढाः अन्धेनैव नीयमाना यथान्धाः न साम्परायः प्रतिभाति बालम् प्रमाद्यन्तं वित्तमोहेन मूढम् अयं लोको नास्ति पर इति मानी पुनः पुनर्वशमापद्यते मे श्रवणायापि बहुभिर्यो न लभ्यः शृण्वन्तोऽपि बहवो यन्न विद्युः आश्चर्यो वक्ता कुशलोऽस्य लब्धा आश्चर्यो ज्ञाता कुशलानुशिष्टः न नरेण वरेण प्रोक्त एषः सुविज्ञेयो बहुधा चिन्त्यमानः अनन्यप्रोक्ते गतिरत्र नास्ति अणीयान्यतर्क्यमणुप्रमाणात् नैषा तर्केण मतिरापनेया प्रोक्तान्येनैव सुज्ञानाय प्रेष्ठ यां त्वमापस्तद्य धृतिर्बतासि त्वादृङ्न भूयान्नचिकेतः पृष्टा जानाम्यहं शेवधिरित्य नित्यं न ह्यध्रुवैः प्राप्यते हि ध्रुवं तत् ततो मया नाचिकेतश्चितोऽग्निः अनित्यैर्द्रव्यैः प्राप्तवानस्मि नित्यम् कामस्याप्तिं जगतः प्रतिष्ठां क्रतोर्नन्त्यमभयस्य पारम् स्तोममहदुर्गायं प्रतिष्ठां दृष्ट्वा धृत्या धीरो नचिकेतोऽत्यस्राक्षीः तन्दुर्दर्शं गूढमनुप्रविष्टं गुहायितं गह्वरेष्ठं पुराणम् अध्यात्मयोगाधिगमेन देवं मत्वा धीरो हर्षशोकौ जहाति एतच्छ्रुत्वा सम्परिगृह्यमर्त्यः प्रवृह्य धर्म्यमणुमेतमाप्य समोदते मोदनीयं हि लब्ध्वा
विवृतं सद्मनचिकेतसं मन्ये अन्यत्र धर्मादन्यत्राधर्मात् अन्यत्रास्मात् कृताकृतात् अन्यत्र भूताच्च भव्याच्च यत्तत् पश्यसि तद्वद सर्वे वेदा यत्पदमामनन्ति तपांसि सर्वाणि च यद्वदन्ति यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण ब्रवीमि ओमित्येतत् एतद्धेवाक्षरं ब्रह्म एतद्धेवाक्षरं परम् एतद्धेवाक्षरं ज्ञात्वा यो यदिच्छति तस्य तत् एतदालम्बनं श्रेष्ठम् एतदालम्बनं परम् एतदालम्बनं ज्ञात्वा ब्रह्मलोके महीयते न जायते म्रियते वा विपश्चित् नायं कुतश्चिन्न बभूव कश्चित् अजो नित्यः शाश्वतोऽयं पुराणः न हन्यते हन्यमाने शरीरे हन्ता चेन्मन्यते हन्तुम् हतश्चेन्मन्यते हतम् उभौ तौ न विजानीतः नायं हन्ति न हन्यते अणोरणीयान् महतो महीयान् आत्मा सृजन्तो निहितो गुहायाम् तमक्रतुः पश्यति वीतशोकः धातुप्रसादान् महिमानमात्मनः आसीनो दूरं व्रजति शयानो याति सर्वतः कस्तं मदामदं देवं मदन्यो ज्ञातुमर्हति अशरीरं शरीरेषु अनवस्थेष्वस्थितं महान्तं विहुमात्मानं मत्वा धीरो न शोचति नायमात्मा प्रवचनेन लभ्यः न मेधया न बहुना श्रुतेन यमेवैष वृणुते तेन लभ्यः तस्यैष आत्मा विवृणुते तनुं स्वाम् नाविरतो दुश्चरितात् नाशान्तो नासमाहितः नाशान्तमानसो वापि प्रज्ञानेनैनमाप्नुयात् यस्य ब्रह्मचक्षत्रं च उभे भवत ओदनः मृत्युर्यस्योपसेचनं कैत्था वेद यत्र सः तृतीया वल्ली ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे परार्धे छायातपौ ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च त्रिणाचिकेताः यस्येतुरीजानानाम् अक्षरं ब्रह्म यत्परम् अभयं तितीशतां पारं नाचिकेतं शकेमहि आत्मानं रसिनं विद्धि शरीरं रसमेव तु बुद्धिं तु सारथिं विद्धि मनः प्रग्रहमेव च इन्द्रियाणि हयानाहुः विषयांस्तेषु गोचरान् आत्मेन्द्रियमनोयुक्तं भोक्तेत्याहुर्मनीषिणः यस्त्वविज्ञानवान् भवति अयुक्तेन मनसा सदा तस्येन्द्रियाण्यवश्यानि दुष्टाश्वा इव सारथेः यस्तु विज्ञानवान् भवति युक्तेन मनसा सदा तस्येन्द्रियाणि वश्यानि सदश्वा इव सारथेः यस्त्वविज्ञानवान् भवति अमनस्कः सदा शुचिः न स तत्पदमाप्नोति संसारं चाधिगच्छति यस्तु विज्ञानवान् भवति समनस्कः सदा शुचिः स तु तत्पदमाप्नोति यस्माद्भूयो न जायते विज्ञानसार्थर्यस्तु मनः प्रग्रहवान् नरः सोऽध्वनः पारमाप्नोति तद्विष्णोः परमं पदम् इन्द्रियेभ्यः परा ह्यर्थाः अर्थेभ्यश्च परं मनः मनसस्तु परा बुद्धिः
बुद्धेरात्मा महान् परः महतः परमव्यक्तम् अव्यक्तात् पुरुषः परः पुरुषान्न परं किञ्चित् सा काष्ठा सा परागतिः एष सर्वेषु भूतेषु गूढोत्मा न प्रकाशते दृश्यते त्वग्रया बुद्ध्या सूक्ष्मया सूक्ष्मदर्शिभिः यच्छेद्वाङ्मनसि प्राज्ञः तद्यच्छेत् ज्ञान आत्मनि ज्ञानमात्मनि महति नियच्छेत् तद्यच्छेत् शान्त आत्मनि उत्तिष्ठति जाग्रत प्राप्य वरान् निबोधत क्षुरस्य धारा निशिता दुरत्यया दुर्गम् पथस्तत्कवयो वदन्ति अशब्दमस्पर्शमरूपमव्ययम् तथा रसम् नित्यमगन्धवच्च यत् अनाद्यनन्तम् महतः परम् ध्रुवम् निशायतन्मृत्युमुखात् प्रमुच्यते नाचिकेतमुपाख्यानम् मृत्युप्रोक्तम् सनातनम् उक्त्वा श्रुत्वा च मेधावी ब्रह्मलोके महीयते यैमम् परमम् गुह्यम् श्रावयेद्ब्रह्म संसदि प्रेतश्राद्धकाले वा तदानन्त्याय कल्पते इति। अथ द्वितीयोऽध्यायः। प्रथमावल्ली। पराञ्चिखान्यव्यतुनः स्वयम्भूः तस्मात् पराम् पश्यति नान्तरात्मन् कश्चिद्धीरः प्रत्यगात्मानमैक्षत आवृत्तचक्षुरमृतत्वमिच्छन् पराचः कामाननुयन्ति बालाः ते मृत्यो यन्ति विदितस्य पाशम् अथ धीरा अमृतत्वम् विदित्वा ध्रुवमध्रुवेष्विह न प्रार्थयन्ते येन रूपम् रसम् गन्धम् शब्दान् स्पर्शांश्च मैथुनान् एतेनैव विजानाति किमत्र परिशिष्यते एतद्वै तत् स्वप्नान्तम् जागरितान्तम् चोभौ येनानुपश्यति महान्तम् विहुमात्मानम् मत्वा धीरो न शोचति यैमम् मध्वदम् वेद आत्मानम् जीवमन्तिकात् ईशानम् भूतभव्यस्य न ततो विजुगुप्सते एतद्वै तत् यः पूर्वम् तपसो जातम् अद्यः पूर्वमजायत गुहाम् प्रविश्य तिष्ठन्तम् यो भूतेभिर्व्यपश्यत एतद्वै तत् या प्राणेन सम्भवति अदितिर्देवतामयी गुहाम् प्रविश्य तिष्ठन्तीम् या भूतेभिर्व्यजायत एतद्वै तत् अरण्यो निहितो जातवेदाः गर्भ इव सुभृतो गर्भिणीभिः दिवे दिव ईद्यो जागृवद्भिः हविष्मद्भिर्मनुष्येभिरग्निः एतद्वै तत् यतश्चोदेति सूर्यः अस्तम् यत्र च गच्छति तन्देवाः सर्वे अर्पिताः तदुनात्येति कश्चन एतद्वै तत् यदेवेह तदमुत्र यदमुत्र तदन्व्यः मृत्योः समृत्युमाप्नोति यैह नानेव पश्यति मनसैवेदमाप्तव्यम् नेह नानास्ति किञ्चन मृत्योः समृत्युम् गच्छति यैह नानेव पश्यति अङ्गुष्ठमात्रः पुरुषः मध्य आत्मनि तिष्ठति ईशानो भूतभव्यस्य न ततो विजुगुप्सते एतद्वै तत् अङ्गुष्ठमात्रः पुरुषः ज्योतिर्वा धूमकः ईशानो भूतभव्यस्य स एवाद्य सविश्वः एतद्वै तत् यथोदकम् दुर्गे वृष्टम् पर्वतेषु विधावति एवम् धर्मान् पृथक् पश्यन् तानेवानुविधावति यथोदकम् शुद्धे शुद्धम् आस्तिक्तम् तादृगेव भवति एवम् मुनेर्विजानतः आत्मा भवति गौतम
द्वितीयावल्ली पुरमेकादशद्वारम् अजस्या वक्रचेतसः अनुष्ठाय न शोचति विमुक्तश्च विमुच्यते एतद्वै तत् हंसशुचिसद्वसुरन्तरिक्षसत् होता वेदिशदतिथिर्दुरोणसत् नृषद्वरसद्रुतसद्व्योमसत् अब्जा गोजा ऋतजा अद्रिजाऋतम् बृहत् ऊर्ध्वम् प्राणमुन्नयति अपानम् प्रत्यगस्यति मध्ये वामनमासीनम् विश्वे देवा उपासते अस्य विस्रंसमानस्य शरीरस्थस्य देहिनः देहाद्विमुच्यमानस्य किमत्र परिशिष्यते एतद्वै तत् न प्राणेन नापानेन मर्त्यो जीवति कश्चन इतरेण तु जीवन्ति यस्मिन्नेतावुपाश्रितौ हन्तत इदम् प्रवक्ष्यामि गुह्यम् ब्रह्म सनातनम् यथा च मरणम् प्राप्य आत्मा भवति गौतम योनिमन्ये प्रपद्यन्ते शरीरत्वाय देहिनः स्थाणुमन्येऽनुसंयन्ति यथा कर्म यथा श्रुतम् य एषु सुप्तेषु जागर्ति कामम् कामम् पुरुषो निर्मिमाणः तदेव शुक्रम् तद्ब्रह्म तदेवामृतमुच्यते तस्मिल्लोकाश्रिताः सर्वे तदुनात्येति कश्चन एतद्वै तत् अग्निर्यथैको भुवनम् प्रविष्टः रूपम् रूपम् प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपम् रूपम् प्रतिरूपो बहिश्च वायुर्यथैको भुवनम् प्रविष्टः रूपम् रूपम् प्रतिरूपो बभूव एकस्तथा सर्वभूतान्तरात्मा रूपम् रूपम् प्रतिरूपो बहिश्च सूर्यो यथा सर्वलोकस्य चक्षुः न लिप्यते चाक्षुषैर्बाह्यदोषैः एकस्तथा सर्वभूतान्तरात्मा न लिप्यते लोकदुःखेन बाह्यः एको वशी सर्वभूतान्तरात्मा एकम् रूपम् बहुधा यः करोति तमात्मस्थम् येऽनुपश्यन्ति धीराः तेषाम् सुखम् शाश्वतम् नेतरेषाम् नित्यो नित्यानाम् चेतनश्चेतनानाम् एको बहूनाम् यो विदधाति कामान् तमात्मस्थम् येऽनुपश्यन्ति धीराः तेषाम् शान्तिः शाश्वती नेतरेषाम् तदेतदिति मन्यन्ते अनिर्देश्यम् परमम् सुखम् कथम् नु तद्विजानीयाम् किमु भाति विभाति वा न तत्र सूर्यो भाति न चन्द्रतारकम् नेमा विद्यतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वम् तस्य भासा सर्वमिदम् विभाति तृतीयावल्ली ऊर्ध्वमूलो वाक्शाखः एषो श्वत्थः सनातनः तदेव शुक्रम् तद्ब्रह्म तदेवामृतमुच्यते तस्मिल्लोकाश्रिताः सर्वे तदुनात्येति कश्चन एतद्वै तत् यदिदम् किञ्च जगत्सर्वम् प्राण एजति निःसृतम् महद्भयम् वज्रमुद्यतम् य एतद्विदुर्मृतास्ते भवन्ति भयादस्याग्निस्तपति भयात्तपति सूर्यः भयादिन्द्रश्च वायुश्च मृत्युर्धावति पञ्चमः य चेदशकद्बोद्धुम् प्राक्शरीरस्य विस्रसः ततः सर्गेषु लोकेषु शरीरत्वाय कल्पते यथा दर्शे तथात्मनि यथा स्वप्ने तथा पितृलोके यथा सुपरीवदृशे तथा गन्धर्वलोके छायातपयोर्यो ब्रह्मलोके इन्द्रियाणाम् पृथग्भावम् उदयास्तमयौ च यत् पृथगुत्पद्यमानानाम् मत्वा धीरो न शोचति
इन्द्रियेभ्यः परं मनः मनसः सत्त्वमुत्तमम् सत्त्वादधिमहानात्मा महतो व्यक्तमुत्तमम् अव्यक्तात्तु परः पुरुषः व्यापको लिङ्ग एव च यं ज्ञात्वा मुच्यते जन्तुः अमृतत्वं च गच्छति न सन्दृशे तिष्ठति रूपमस्य न चक्षुषा पश्यति कश्चनैनम् हृदा मनीषा मनसा विक्लुप्तः य एतद्विदुरमृतास्ते भवन्ति यदा पञ्चावतिष्ठन्ते ज्ञानानि मनसा सह बुद्धिश्च न विचेष्टति तामाहुः परमां गतिम् तां योगमिति मन्यन्ते स्थिरामिन्द्रियधारणाम् अप्रमत्तस्तदा भवति योगो हि प्रभवाप्ययौ नैव वाचा न मनसा प्राप्तुं शक्यो न चक्षुषा अस्तीति ब्रुवतोऽन्यत्र कथं तदुपलभ्यते अस्तीत्येवोपलब्धव्यः तत्त्वभावेन चोभयोः अस्तीत्येवोपलब्धस्य तत्त्वभावः प्रसीदति यदा सर्वे प्रमुच्यन्ते कामा येऽस्य हृदिश्रिताः असमर्थ्यमृतो भवति अत्र ब्रह्म समश्नुते यदा सर्वे प्रभिद्यन्ते हृदयस्येह ग्रन्थयः असमर्थ्यमृतो भवति एतावध्यनुशासनम् शतञ्चैका च हृदयस्य नाड्यः तासाम् मूर्धानमभिनिसृतैका तयोर्ध्वमायन्नमृतत्वमेति विश्वङ्गण्या उत्क्रमणे भवन्ति अङ्गुष्ठमात्रः पुरुषोऽन्तरात्मा सदा जनानाम् हृदये सन्निविष्टः तं स्वात् शरीरात् प्रवृहेन्मज्जादिवेशीकाम् धैर्येण तं विद्याच्छुक्रमवृतमिति मृत्युप्रोक्तां नाचिकेतोऽथ लब्ध्वा विद्यामेतां योगविधिं च कृत्स्नम् ब्रह्मप्राप्तो विरजो भूद्विमृत्युः अन्योऽप्येवं यो विदध्यात्ममेव ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्तिः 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 इति कृष्णयजुर्वेदीय कठोपनिषत् समाप्ता ॐ तत्सत् Okay, I will just take few minutes before we switch to Ishavasya. So just going over the principal points in Kathopanishad. The first Valli, when we started, it started with the anecdote of Nachiketa, and his Vairagya was shown through that first Adhyaya, how he didn't want anything other than Atma Gnana. And then in Dvitiya Valli, what kind of Viveka did Nachiketa have so as to express, which manifested as this kind of Vairagya in him. So how he had the Viveka of what is Shreyas and Preyas in life, what is the ultimate good, what is the long-term good, and what is the short-term good. So that was the highlight. What kind of Viveka did Nachiketa have? That got highlighted. And with that, stuti, sadhakas are expected to have, to entertain that kind of viveka in our life. So then, the Gnanam itself was praised by Yamaraja in that second Adhyaya, that how this knowledge about the self is so rare, and anybody even teaching this is rare, anybody listening to this is rare, because one has to teach it as not something different,
from oneself and to the Shishya as not being different from oneself. So, so the Gnana Stuti was done in that manner. Then ultimately, before starting the Upadesha, that Omkara Upasana, Etadalambanam Shreshtam, that was introduced to Nachiketa. And then finally, the Gnanam was mentioned in verse, in mantra 18th, Na jayate vimriyate va vipaschita. That this Atma, this self, is not born, is not, it does not die, it does not go through the sixfold transformations which we saw in Tattva Bodha. So, why? Because it is Ajaha, it is not something that is born. Why? Because it is Nitya, because it is not in the realm of time. Why? Because it is Shashvata, it is Puranaha. So in this way, na hanyate hanyamane sharire. So in this way, the Atma Gnan was presented in mantra 18th and 19th. That there is no kartrutva, bhoktrutva in Atma. So na hanyate hanyamane sharire. Even when the body dies, this Atma doesn't die. And those who think that this self dies, they do not know the real nature of the self. So in that second adhyaya, the Gnanam was essentially said. So I'm just highlighting the key points. Okay. So then in third Valli, then the whole process of how to know this knowledge. That sadhanam was told that you need a sharp mind, an integrated mind, so that a ratha rupaka was given. How your buddhi should be the sarthi, how your man, buddhi, indriya, etc. should be in one control. So that rupaka was given, and then in mantra 9 and 10, how to make our mind focus, how to make our mind more subtle, and how to focus on that more subtle element. That whole process was given, and from individual, then how to make the jump to the total, how to slowly identify to more and more subtle thing, from Vishaya to Indriya, from Indriya to Mana, from Mana to Buddhi, from individual Buddhi to the Samashti Buddhi. So then there was a jump. So up to certain point, the idea was focus on more subtle thing. Then now from the subtlest of the individual personality, you connect to the subtlest of the total. Mahatah Paramabhyaktah. And then, what is it? Sakashta Saparagatihi. So then there is a then there is a kind of quantum jump, but that whole process of how to disidentify or de-identify, that was given. So Tritiya Valli essentially told us the process to know this Gnanam that was said in second adhyaya, second Valli. So with that, with the first adhyaya, the whole Shravanam part is done. The whole main teaching is done. Now the same teaching is being unfolded in different ways through the rest of the three Vallis in the second adhyaya. So it is of the nature of Mananam. The second adhyaya is of the nature of Mananam, where the same truth that was unfolded in second Valli and third Valli, where the means was shown, that is kind of presented. So yeah, so I am not going to go over all that. So basically all of the rest of the three Vallis
are in the form of that mananam. The last Valli, Shashti Valli, uh, is uh, emphasizing that Brahma Asti. Then don't think that such a thing doesn't exist. It exists. And so all the mantras there are in support of how Brahma Asti. Because if Brahma was not there, then these universe would not be functioning as though out of fear. Sun rises every day as though out of fear. Uh, so all the actions that we see in these natural forces, as though they don't transgress their assigned task. Why? They must be out of fear, they must be doing this. So Brahma Asti, the one of fear of whom these natural forces, these deities are functioning in this manner. They're functioning under some reverential. And who is that? That Brahman Asti. So that Shashti Valli is essentially emphasizing that yes, Brahma Asti, such a thing is there. So that was just a quick recap, refreshing of our Kathopanishad. And now we will go to Ishavasya Upanishad. So let's chant Ishavasya Upanishad. Prachiji, I have some work to go out. Ishavasyopanishad. Okay, yeah, you can, whoever cannot join that. Yeah. I have some work. Yeah, thanks. Yeah. Yes, please start. पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति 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 ॐ ईशावास्यमिदं सर्वं यत्किञ्च जगत्यां जगत् तेन त्यक्तेन भुञ्जीथाः मा गृधः कस्य स्विद्धनम् कुर्वन्नेवेह कर्माणि जिजीविषेच्छतं समाः एवं त्वयि नान्यथेतोऽस्ति न कर्म लिप्यते नरे सूर्यानां ते लोकाः अन्धेन तमसावृताः तांस्ते प्रेत्याभिगच्छन्ति ये केचात्महनो जनाः अनेजदेकं मनसो जवीयः नैनद्देवा आप्नुवन् पूर्वमर्षत् तद्धावतो ज्ञानत्येति तिष्ठत् तस्मिन्नपो मातरिश्वा दधाति तदेजति तन्नैजति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः यस्तु सर्वाणि भूतानि आत्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते यस्मिन् सर्वाणि भूतानि आत्मैवाभूद्विजानतः तत्र को मोहः कः शोकः एकत्वमनुपश्यतः सपर्यगाच्छुक्रमकायमव्रणम् अस्नाविरं शुद्धमपापविद्धम् कविर्मनीषी परिभूः स्वयंभूः याथा तथ्यतोऽर्थान्यदधात् शाश्वतीभ्यः समाभ्यः अन्धन्तमः प्रविशन्ति ये विद्यामुपासते ततो भूय इव ते तमः यो विद्यायां रताः अन्यदेवाहुर्विद्यया अन्यदाहुरविद्यया इति शुश्रुमधीराणाम् येनस्तद्विचचक्षिरे विद्याञ्च यस्तद्वेदो भयं सः अविद्यया मृत्युं तीर्त्वा विद्यया अमृतमश्नुते अन्धन्तमः प्रविशन्ति ये सम्भूतिमुपासते
ततो भूय इव ते तमः यौ सम्भूत्याम् रताः अन्यदेवाहुः सम्भवात् अन्यदाहुरसम्भवात् इति शुश्रुमधीराणाम् येनस्तद्विचचक्षिरे सम्भूतिम् च विनाशम् च यस्तद्वेदोभयम् सः विनाशेन मृत्युम् तीर्त्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापिहितम् मुखम् तत्त्वम् पूषन्न पावृणु सत्यधर्माय दृष्टये पूषन्नेकर्षेयमसूर्यप्राजापत्य व्यूहरश्मीन् समूहतेजः यत्ते रूपम् कल्याणतमम् तत्ते पश्यामि योऽसावसौ पुरुषः सोऽहमस्मि वायुरनिलममृतमथेदम् भस्मान्तम् शरीरम् ॐ क्रतो स्मर कृतम् स्मर क्रतो स्मर कृतम् स्मर अग्नेन सुपथाराये अस्मान् विश्वानि देववयुनानि विद्वान् योऽध्यस्मज्जुहुराणमेनः भूयिष्ठान्तेन उक्तिम् विधेम ॐ पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 इति ईशावास्योपनिषत् ॐ पूर्णमदः पूर्णमिदम् पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः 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 ॐ ईशावास्यमिदं सर्वम् यत्किञ्च जगत्याम् जगत् तेन त्यक्तेन भुञ्जीथाः मा Pungoji, you can stop sharing. कुर्वन्नेवेह कर्माणि जिजीविषेष्यतम् समाः एवं त्वयि नान्यथेतोऽस्ति It's doing again. कर्म Okay, so Not we sure just what happened though. Sorry. no, we completed it, and for some reason it was looping. So I just closed the screen. I Let closed me. it. So no, Pungoji, we completed it, Yeah, but I don't know how to stop it. That's what I'm trying to say. but I stopped it already. Oh, it's playing on my side. Okay. Okay. So you can close the screen, and so it's not in the share button. I'll stop the share button. Yeah. So just 2-3 points in Ishavasya Upanishad. So the first mantra is giving us the vision. What is Ishvara, and through that vision, we should, we should see the Jagat not as something different, but as a manifestation of Ishvara. And tena tyaktena punjitaha magruta kasya sviddhanam. So that's what kind of lifestyle is needed for that the mantra is telling. Then so this is the gnanam that is said. What is Ishvara? And Jagat should be seen not as something separate from Ishvara. That knowledge alone is unfolded. How to see this, what is Ishvara, that alone is unfolded in mantra 3 to 8. So how Ishavasya is presented is, it is essentially giving us the twofold lifestyles that are talked in Bhagavad Gita, Gnana Nishta and Karma Nishta. So the mantras 3 to 8, or 1 mantra first and 3 to 8, are essentially highlighting that Gnana Nishta,
element. The second mantra is those who are not able to dwell in this bhavana, in this knowledge or even bhavana, for them, kurvan neveha karmani jijivishet shatam samaha evam tvai nanyatetosti na karma lipyate nare. For them, they should live, they should continue to perform karma. So that life of karma is being recommended for them as part of Antakaran Shuddhi, so that they become ready for this knowledge. Which knowledge? Ishavasyam idam sarvam. So that is how the break of Ishavasya is. And that second mantra is then unfolded from mantra 9 to the rest of the Upanishad, 18th. So how in the sadhaka's life there should be both karma and upasana, not just so there should be meditations as well as karma. So that is essentially, and there is sambhuti and asambhuti, etc., etc. as well. But that's the primary breakdown of Ishavasya Upanishad. The mantras 6, 7, and 8, they talk about the nature of, okay, if Jagata is, how is Jagata Ishvara? And how is this knowledge of the wise? Then it says, Yastu Sarvani Bhutani Atmani Eva Anupashyati, the one who sees all the beings in oneself, and Sarva Bhuteshu Chatmanam Tato na Vijigupsate, and oneself in all beings, that person, he doesn't Vijigupsate, he doesn't have hatred for anybody, because there is no second thing. So that is the prime, why does he see everything as Ishvara? Why does he see Jagat as Ishvara? Because he has now understood that there is no second thing. And then the same thing is highlighted. How can this kind of person have any delusion in his life, any shoka in his life, when he is seeing ekatva, non-duality everywhere? So yeah, these are some of the mantras we can dwell on when we are referring to Ishavasya, and then we can just remind ourselves of, even when we are doing karma yoga, how the Upanishad wants us to, have upasana as well in our life. So don't just do, don't ignore this aspect, upasana aspect, which will help our emotional being. It will help nourish our emotional being, and it will help make that emotional being more subtle. So, okay, so now we'll continue with the rest of the chanting tomorrow. Om Purnamada Purnamidam Purnat Purnamudachyate Purnasya Purnamadaya Purnameva Vashishyate. Om Shanti Shanti Shanti. Harihi Om Shri Gurubhyo Namaha. Harihi Om. Harihi Om. Hari Om. Hari Om. Hari Om. Hari Om.